राकाचन्द्रसमानकान्तिवदना नाकादिराजस्तुता मूकानामपि कुर्वती सुरधुनी नीकाशवाग्वैभवम् श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सता एका पुण्यपरम्परा पशुपतेः आकारिणी राजते जाता शीतलशैलतः सुकृतिनां दृश्या परं देहिनां लोकानां क्षणमात्रसंस्मरणतः सन्तापविच्छेदिनी आश्चर्यं बहुखेलनं वितनुते नैश्चल्यमाबिभ्रति कम्पायास्तटसीं निकापितटिनी कारुण्यपाथोमयी परामृतजरीप्लुता जयति नित्यमन्तश्चरी भुवामपि बहिश्चरी परमसंविदेकात्मिका महद्भिरपरोक्षिता सततमेव काञ्चीपुरे ममान्वहमहमतिः मनसि भातु माहेश्वरी चराचरजगन्मयीं सकलहृन्मयीं चिन्मयीं गुणत्रयमयीं जगत्त्रयमयीं त्रिधामामयीं परापरमयीं सदा दशदिशां निशार्मयीं परं सततसन्मयीं परमचिन्मयीं शीलयीं भवाम्बोधौ नौकां जडिमविपिने पावकशिकां प्रणम इन्द्रादीनाम् अधिमुकुटमुत्तं सकलिकां जगत्तापे ज्योत्स्नाम् अकृतकवचः पञ्चरपुटे शुकस्त्रीं कामाक्ष्या मनसि कलये पादयुगळीं पराविद्या हृद्याश्रित मदनविद्यामरकत प्रभानीलालीला परवशितशूलायुधमनाः तमः पूरं दूरं चरणनतपौरन्दरपुरी मृगाक्षी कामाक्षी कमलतरलाक्षी नयतु मे समरविजयकोटि साधकानन्दधाटी मृदुगुणपरिपेटी मुख्यकादम्बवाटी मुनिनुतपरिपाटी मोहिता जाण्डकोटी परमशिववधूटी पातु मां कामकोटी यस्या वाटी हृदयकमलं कौसुमीयोगभाजां यस्याः पीठी सततशिशिरा शीकरैर्माकरन्दैः यस्याः पेटी श्रुतिपरिचलन् मौलिरत्नस्य काञ्ची सा मे सोमाभरणमहिषी साधयेत् काङ्क्षितानि कुण्डलिकुमारि कुटिले चण्डिचराचर सवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिधाकृतिर्भिदाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम् अन्तरपि बहिरपि त्वं जन्तुततेः अन्तकान्तकृदहन्ते चिन्तितसन्तानवतां सन्ततमपि तन्तनीषि महिमानं गिरां दूरौ चोरौ जडिमतिमिराणां कृतजगत् परित्राणौ शोणौ मुनिहृदयलीलैकनिपुणौ न कैस्मेरौ सारौ निगमवचसं खण्डितभव
ग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये जपालक्ष्मी शोणग जनित परमज्ञाननलिनी विकासव्यासङ्ग विफलित जगज्जाड्यगरिमा मनः पूर्वाद्रम्ये तिलकयतु कामाक्षि तरसा तमस्काण्डद्रोही तव चरणपाथो जरमणः वरीवर्तुस्थेमा त्वयि मम गिरां देवि मनसः नरीनर्तु प्रौढा वदनकमले वाक्यलहरी चरीचर्तु प्रज्ञा जननि जडिमानः परजने सरीसर्तु स्वैरं जननि मयि कामाक्षि करुणा नीलोऽपि रागमधिकं जनयन् पुरारेः लोलोऽपि भक्तिमधिकां दृढयन्नराणां वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षि नृत्यतु मयि त्वदपाङ्गपातः अत्यन्तशीतलम् अतन्द्रयतु क्षणार्धम् अस्तोकविभ्रमम् अनङ्गविलासकन्दम् अल्पस्मितादृतम् अपारकृपाप्रवाहम् अक्षिप्ररोगमचिरान् मयि कामकोटि कैवल्यदाय करुणारसकिङ्कराय कामाक्षि कन्दलित विभ्रमशङ्कराय आलोकनाय तव भक्तशिवङ्कराय मातर्नमोऽस्तु परतन्त्रितशङ्कराय संसारघर्मपरिताप जुषां नराणां कामाक्षि शीतलतराणि तवेक्षितानि चन्द्रातपन्ति घनचन्दनकर्दमन्ति मुक्ता गुणन्ति हिमवारि निषेचनन्ति बाणेन पुष्पधनुषः परिकल्प्यमान त्राणेन भक्तमनसां करुणाकरेण कोणेन कोमलदृशग तव कामकोटि शोणेन शोषय शिवे मम शोकसिन्धुम् अज्ञातभक्तिरसम् अप्रसरद्विवेकम् अत्यन्तगर्वम् अनधीतसमस्तशास्त्रम् अप्राप्तसत्यम् असमीपगतं च मुक्तेः कामाक्षि मामवतु ते करुणाकटाक्षः इन्दाने भववीति होत्र निवहे कर्मौगचण्डानिल प्रौढिं न बहुलीकृते निपतितं सन्तापचिन्ताकुलम् मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः कर्पूरैरमृतैर्जगज्जननि ते कामाक्षि चन्द्रातपैः मुक्ताहारगुणैर्मृणालवलयैः मुग्धस्मितश्रीरियम् श्रीकाञ्चीपुरनायिके समतया संसूयते सज्जनैः तत्तादृङ्मम तापशान्तिविधये किं देवि मन्दायते चेतशीतलयन्तु नः पशुपतेः आनन्दजीवा तवः नम्राणां नयनाध्वसीमसु शरच्चन्द्रतपोपक्रमाः संसाराख्यसरोरुहाकरखली
कारे तुषारोत्कराः कामाक्षी स्मर कीर्तिबीजनिकराः त्वन्मन्दहासाङ्कुराः सूतिष्वेतिमकन्दलस्य वसतिः शृङ्गारसारश्रियः पूर्तिः सूक्तिझरि रसस्य लहरी कारुण्यपाथो निधेः वाटी काचन कौसुमी मधुरिम स्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी क्रीडालोलकृपा सरोरुहमुखी सौधाङ्गणेभ्यः कवी श्रेणीवाक्परिपाटिकामृतझरी सूतिगृहेभ्यः शिवे निर्वाणाङ्कुर सार्वभौमपदवी सिंहासनेभ्यस्तव श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्कणेभ्यो नमः कवित्वश्रीमिश्री करणनिपुणौ रक्षणचणौ विपन्नानां श्रीमन् नलिनमशृणौ शोणकिरणौ मुनीन्द्राणामन्तः करणशरणौ मन्दसरणौ मनोज्ञौ कामाक्ष्या दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्मात् अपि च परयोर्मुक्तिकरयोः नखश्रीभिर्ज्योत्स्ना कुलिततुलयोर्ताम्रतलयोः निलीये कामाक्ष्या निगमनुतयोर्नाकिनतयोः निरस्तप्रोन्मीलन् नलिनमदयोरेव पदयोः रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मतितितमिराभ्यां नकरुचां निधेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते यशस्सूते मातः मधुरकवितां पक्ष्मलयते श्रियं धत्ते चित्ते कमपि परिपाकं प्रथयते सतां पाशग्रन्थिं शिथिलयति किं किं न कुरुते प्रपन्ने कामाक्ष्याः प्रणतिपरिपाटी चरणयोः मनीषां माहेन्द्रीं ककुभमिव ते कामपि दशां प्रधत्ते कामाक्ष्याः चरणतरुणादित्यकिरणः यदीये सम्पर्के धृतरसमरन्दा कवयतां परिपाकं धत्ते परिमलवती सूक्तिनलिनी भुवनजननि भूषा भूतचन्द्रे नमस्ते कलुषशमनिकम्पा तीरगेहे नमस्ते निखिलनिगमवेद्ये नित्यरूपे नमस्ते परशिवमयि पाश छेदहस्ते नमस्ते शुभ